पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मीनस्य तां तां वृणे आदित्यवन्ये तपसोऽधि जातो वनस्पति सवरुक्षोदबिल्वः तस्य फलानि तपसानि दन्तो मायावन्तरायाच्च बाह्य अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुब्धिभासामलां ज्येष्ठामलक्ष्मीं नाशकाम्यहम् अभूतिमसमृद्धिं च सर्वानुर्नुद मे गृहातु गन्धद्वारां दुरादिश्च नित्यपुष्टां करीषिणीम् ईश्वरेकं सर्वभूतानां दामिभोपव्वये श्रियं मनसक्ता ममाकोतिं वाचस्यद्यमसीमहि पशूनां रूपमन्नस्यामहि श्रीसहितां यशः कर्धमेन प्रजा भूता महि सम्भव कर्धमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्त स्निग्धानि चिक्ले तव समे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः तार्द्रां यत्करिणीं यष्मिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावः ताममावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देहं कामस्वं पुरुषानहम् ह्यश्च्युतिवृतो भूत्वा जुहुयाद्वज्ववन् पद्माक्षिर्पद्मसम्भवे त्वं मां भजस्व पद्माक्षरेण सौख्यं लभाम्यहम् अश्वदायी गोदायी धनदायी महाधने धनं वेदशतां देवी सर्वकामान् च देहि मे पुत्रपौत्रधनं धान्यम् अश्वस्वादिगवेरधं प्रजानां भवसि माता आयुष्मन्तं करोतु मां चन्द्राभा लक्ष्मी मीसा धनमग्ने धनं भायुर्धनं सूर्यो धनं वसुः धनमिन्दो बृहस्पतिर्वरुणं धनमस्तुते वैनतेय सोमं विप रुद्रः सोमं धनिष्ठ सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च माच्चर्यो लोभो न सुभामतिः भवन्त्यत पुण्यानां भक्तानां श्रीसूक्तं जपेस्तदा वर्षं तु ते विभावरीदिवो अभ्रस्य विद्युतः रोहं तु सर्वबीजान्युव ब्रह्मद्विषो जहि पद्मप्रिये पद्मने पद्महस्ते पद्मालये पद्मदलायताक्षि विश्वप्रिये विष्णुमनोनुकूले तत्पादपद्मं मयि सन्निधस्व यासा पद्मासनस्था विपुलघटितटी पद्मभद्रायताक्षि गम्भीरावर्तनाभिः स्तनभरणमिता सुप्रवस्तोत्तरीम्या लक्ष्मीं दिव्यैर्गजेन्द्रैर्मणिगणखचितैः स्थापिता हेमकुम्भैः नित्यं स्थापद्महस्तमं वस्तु गृहे सर्वमङ्गलमण्डकटाक्षलब्धविभवद्भ्रीं